बहिभुजं मयूरं राष्ट्रपक्षी इति मन्यन्ते अहमेव योग्यः। सत्यं सत्यम् अहमेव राष्ट्रपक्षी। को न जानाति तव ध्यानावस्थां? मौनं धृत्वा वराकान् मीनान् चलेन अधिगृह्य क्रूरतया भक्षयसि। धिक् त्वाम् अवमानितं खलु सर्वं पक्षिकुलं त्वया। हे सर्पपक्षक नर्तनात् अपरं किं जानासि? श्रूयतां श्रूयतां। मम नृत्यं तु प्रकृते आराधना। पश्य चारुवर्तुलचन्द्रिका शोभितानां मम पिच्चानाम् अपूर्वं सौन्दर्यं। मम केकारवशिरस्य कोकिलः अपि लज्जते। मम शिरसि राजमुकुटमिव शृङ्खः स्थापिता विधात्रा। एवम् अहं पक्षिराजः कृतः। रे मयूरः अलम् अतिविकतनेन मधुमासे आम्रवृक्षे स्थित्वा यदा अहं पञ्चमस्वरेण गायामि तथा स्तोतारः कथयन्ति। काकः कृष्णः पिकः कृष्णः को वेदपि काकयोः वसन्तसमये प्राप्ते काकः काकः पिकः पिकः। रे परभृतः तर्हि अहं तव सन्तितं न पालयामि। कुत्र स्योऽपि कः अहमेव करुणापरः पक्षिसम्राट् काकः। शान्तं शान्तम् अहमेव नीरक्षीरविवे पक्षिणां राजा। धिक् त्वाम् अहमेव सर्वशिरोमणिः। अलम् अलम् मितः कलहेन अहं प्रकृति एव युष्माकं जननी। यूयं सर्वैः मम प्रियाः सर्वेषामेव महत्त्वं विद्यते यथा समयं सर्वैः एव मे शोभा न तावत् कलहेन समयं वृथा यापयेत। मिलित्वा एव मोदत्वं जीवनं सरसमयं कुरुध्वम्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् भार्गवे। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। Are we not reminded of the age-old days where